संस्कृतसुरभि संस्कृतसुरभि सरस्वती रसधारा धारा रसधारा शास्त्रज्ञानप्रकाश शास्त्रज्ञानप्रकाश जानना वीणाध्वनिः संस्कृतसुरभि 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 संस्कृतसुरभि। श्री गुरुभ्यो नमः। हरिः ओम्। नमः सर्वेभ्यः समुपस्थितेभ्यः प्रात्यक्षिकेभ्यः आन्तर्जालिकेभ्यः उपस्थास्यद्भ्यश्च सन्दर्शकेभ्यः समेभ्योऽपि मामकानि स्वागतवचांसि सङ्गिरन्। तत्रादौ अद्यतनीं प्रस्तुतिम् आरिरम्भिषे। आदौ मधुकृष्णः वैदिक्या गिरा वाणीम् अभिष्टवीति। ओम श्री गुरुभ्यो नमः। हरिः ओम। बलित्था इत्था बड्बलित्था तत्तदित्था बड्बलित्था तत् इत्था तत्तदित्था इत्था तद्वपूषे वपूषे तदित्था इत्था तद्वपूषे तद्वपूषे वपूषे तत्तद्वपूषे धायि धायि वपूषे तत्तद्वपूषे धायि वपूषे धायि धायि वपूषे वपूषे धायि दर्शतं दर्शतं धायि वपूषे वपूषे धायि दर्शतं धायि दर्शतं दर्शतं धायि धायि दर्शतं देवस्य देवस्य दर्शतं धायि धायि दर्शतं देवस्य दर्शतं देवस्य देवस्य दर्शतं दर्शतं देवस्य भर्गो भर्गो देवस्य दर्शतं दर्शतं देवस्य भर्गाः देवस्य भर्गो भर्गो देवस्य देवस्य भर्गः सहासो सहासो भर्गो देवस्य देवस्य भर्गः सहासः भर्गः सहासः सहासो भर्गो भर्गः सहासो यतो यतः सहासो भर्गो भर्गः सहासो यतः सहासो यतो यतः सहासो सहासो यतो जनि जनि यतो यतः सहासो सहासो सहासः सहासो यतो जनि यतो जनि जनि यतो यतो जनि जनीति जनि यदीमी यदीमी यद्यदि मुप मुपोपेमी यद्यदि मुप ईमुपोपेमी मीमुपह्वरते ह्वरात ह्वराते पोमेमी मुपह्वरते उपह्वरते ह्वरते ह्वरत उपोपह्वरते साधाते साधाते ह्वरत उपोपह्वरते साधाते ह्वरते साधाते साधाते ह्वरते ह्वरते साधाते मतिर्मतिः साधाते ह्वरते ह्वरते साधाते मतिः साधाते मतिर्मतिः साधाते साधाते मतिर्ऋतस्य ऋतस्य मतिः साधाते साधाते मतिर्ऋतस्य मतिर्ऋतस्य ऋतस्य मतिर्मतिर्ऋतस्य धेना धेना ऋतस्य मतिर्मतिर्ऋतस्य धेना ऋतस्य धेना धेना ऋतस्य ऋतस्य धेना अनयन्तानयन्त धेना ऋतस्य ऋतस्य धेना अनयन्त धेना अनयन्त अनयन्त धेना धेना अनयन्त सश्रुतः सश्रुता अनयन्त सश्रुता सश्रुता सश्रुत अनयन्त धेना धेना अनयन्त सश्रुताः अनयन्त सश्रुतः सश्रुता अनयन्त धे अनयन्त सश्रुताः सश्रुत इति सश्रुताः। हरिः ओम्। धन्यवादाः। अधुना अग्रे सुभाषितसरणिः। सिंहः शिशुरपि निपतति मदमलिनकपोलभित्तिषु गजेषु प्रकृतिरियं सत्त्ववतां न खलु वयस्तेजसां हेतुः। अमुं श्लोकं तत्र महाकविः भर्तृहरिः शतकत्रये आदिमे शतके सन्ददर्भ। शिशुरपि सिंहः ह्रस्वोऽपि अल्पवयस्कोऽपि सिंहः गजमाक्रम्य स्वीयं शौर्यं दर्शयति।
यतः सत्त्ववान् मानी पुरुषः प्राणी शत्रुं तिरस्कृत्यैव निर्वर्तते अल्पवयस्कोऽपि सः तं पराक्रम्यैव पराजित्यैव सः निर्वर्तते इति अस्य श्लोकस्य तात्पर्यम्। एवमेव वयम् अनेकाः कथाः शृण्मः। यथा ध्रुवः अल्पे एव वयसि राज्यं पितरं मातरं च परित्यज्य वनं गत्वा तत्र भगवन्तमुपातिष्ठत्। अथ प्रह्लादः अल्पे वयस्येव स्वपितृकृतं किमपि कष्टं सहमानः सन् सः धैर्येण तथैव तस्थौ। अथ च इदानीन्तने युगेऽपि अनेके युवानः अथ च पञ्चवर्षदेशीयाः बालाः अपि स्ववैभवं पराक्रमं च दर्शयन्ति इत्येवं पश्यामः। अतः बालोऽपि तेजस्वी पराक्रमेणैव सर्वान् स्पृहयति इति अस्य श्लोकस्य तात्पर्यम् इत्युक्त्वा विरमामि। अग्रे पृथुः लोभी मत्सरी च इत्यमुं पाठं पठति। श्रीगुरुभ्यो नमः। हरिः ओम्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। लोभो मत्सरश्च पुरुषस्य श्रेयः पन्थानम् अवरुन्धाते। मत्सरी पुरुषः परस्य हानिम् एवात्मनो लाभं मन्यते। लोभी तु लोभेनान्धीकृतो गर्तपातं न पश्यति। श्रूयते च अत्र काचित् कथा। यथा आस्ताम् एकस्मिन् ग्रामे सुन्दरनामानौ द्वौ पुरुषौ। तयोः सुन्दो अतीव लोभी, सुन्दरो अत्यन्तं मत्सरी च आसीत्। तावेकदा चराचरगुरुं भगवन्तं परमेश्वरं प्रत्यक्षीकर्तुं क्वचित् शिवमन्दिरं तपस्तेपाते। तयोस्तपसा प्रीतो भवानीपतिः सद्य एवाविर्भूय जगाद। भोः साहसिकौ युवयोः अनन्यसाधारण्य भक्त्या तुष्टोऽस्मि। अलं भूयसा तपसा वरं वृणीतं यद्वरिष्येथे तद्दास्यामि। परन्तु यः प्रथमं यद्वरिष्यते ते तल्लभेत। अन्यस्तु तदेव द्विगुणं लप्स्यते इति। भगवतो महादेवस्य तद्वचनं श्रुत्वा लोभी सुन्दः न अहम् आदौ वरं वृणे। अयं मम सखा भूरि द्रविणं याचयिष्यते। तदेव द्विगुणं मया लभ्यते इति विचिन्त्य स्वयं तूष्णीमास्त। परस्योत्कर्षम् असहमानो मत्सरी सुन्दरस्तु लोभिनं वञ्चयितुकामः साष्टाङ्गप्रणिपत्य शिवम् अभ्यर्थयामास। हे भगवान् भक्तवत्सल, यदि मयि प्रसन्नोऽसि, यदि च ते मय्यनुकम्पा, तर्हि ममैकनयनं मन्धीभवतु इति। तथास्तु इति शूलिनोक्ते। मत्सरी सद्य एवैकाक्षो जातः। लोभिनस्तु द्वे अप्यक्षिणी उपहते अभूताम् इत्युक्त्वा अत्रैव स्थापयामि। श्रीकृष्णार्पणमस्तु। धन्यवादः। अधुना वेदांशः ध्रुवचरितं पठति। श्रीगुरुभ्यो नमः। हरिः ओम्। पूर्वकाले उत्तानपादः नाम राजा आसीत्। तस्य भार्ये सुनीतिः सुरुचिः इति। सुरुचिः भर्तुः प्रेयसी न
सुनीतिः। अतः तां राजा गृहात् बहिः स्थापयामास। सुरुचेः पुत्रः उत्तमः, सुनीतेः पुत्रः ध्रुवः। कदाचित् राजा उत्तमं स्वाङ्के उपवेश्य लालयति स्म। तदा स्वपितुः अङ्के अहमपि उपविशामि इति ध्रुवकुमारस्य स्पृहा जाता, किन्तु सुरुचिः तं निवारितवती। यदि नृपासनम् इच्छसि गर्भे जन्म लब्धुं भगवन्तं प्रार्थयस्व इति उक्तवती। तदा ध्रुवः रुदन् स्वमातुः अन्तिकं गत्वा सुरुच्या कृतम् अवमानं निवेदयामास। सुनीतिः उत्तमस्थानं प्राप्तुं भगवन्तं नारायणं प्रार्थयस्व इति अवोचत्। तदा जननीं नत्वा ध्रुवः तपसे वनं जगाम। नारदस्य उपदेशेन भगवन्तं ददर्श। भगवद् अनुग्रहेण अन्यैः अनधिष्ठितम् उत्तमं ध्रुवस्थानं प्राप्तवान्। सः भगवन्तम् एवम् अस्तौत्। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांस्तहस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। श्रीकृष्णार्पणमस्तु। धन्यवादः। अधुना सुधर्मा पृथुमधिकृत्य किञ्चित् वदति। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्ति पुरा अङ्गभूपालस्य तनयः वेनः नाम प्रकृत्या एव क्रूरः अधार्मिकः ईश्वरद्रोही च। सः राज्यश्रियं प्राप्य मदोद्धतः सर्वं तृणायावमन्यत्। सर्वान् यज्ञयागादीन् वैदिकसदाचारान् च बलेन न्यवारयत्। तस्य अस्मिन् धर्मविप्लवे सञ्जाते नष्टसज्जनश्रियं लोकं विलोक्य भृग्वादिमहर्षिगणः तं सन्मार्गे प्रवर्तयितुं बहुधा प्रायतिशत। किन्तु सः ऐश्वर्यमदान्धः ऋषीणां तदीयमुपदेशम् अवजज्ञ। तथा हि अहङ्कारदाह मूर्छान्धकारिता हि राजप्रकृतिः उद्दामदर्पादिभिः स्थगितश्रवणविवराः तदीयं वचनं नाशृण्वन्ति। शृण्वन्तोऽपि गजनिमीलितेनावधीरयन्तः खेदयन्ति हितोपदेशदायिनो गुरुम्। ततः क्रोधाविष्टाः महर्षयः अयं दुरात्मा मारणीयः इति निश्चित्य विना अस्त्रं केवलं हुङ्कृतैस्तं तत्क्षणमेव निजघ्नुः। सञ्जाते च वेन संहारे विधूतराजो देशः चोरदस्युभिराकीर्णः समजनि। तमिमम् उदन्तं निविवेदैषवः प्रजाः शरणं जग्मुर्मुनीन्। एतां लोकविपत्तिं शमयितुं कृतसङ्कल्पाः ब्रह्मर्षयः अराजाशङ्कया व्याकुलाः सन्तः पुत्रहीनस्य वेनस्य वर्ष्मममन्थुः। तदा प्रथमतः तस्य ऊरुदेशात् कृष्णवर्णः ह्रस्वाङ्गः निषादः नाम पुरुषः समुत्पन्नः, यः वेनस्य निखिलं पापं स्वस्मिन् समाधाय वनं प्रतस्थे। तदनु यदा विप्रैस्तस्य वपुषः दक्षिणहस्तम् अमथ्नन् तदा तस्मात् साक्षात् भगवतो विष्णोः अंशभूतः परमतेजस्वी लक्षितचक्रवर्तिलक्षणः पृथुः प्रादुर्बभूव। तस्य वामहस्ताच्च
लक्ष्म्याः अवतारभूता अर्चिर्नाम दिव्यकन्या च समजनि या पश्चात् तस्य राज्ञी बभूव। एवं समतिक्रान्तेषु केषुचित् दिवसेषु पृथोः यौवराज्याभिषेकं चिकीर्षवः सन्तः उत्तमे मुहूर्ते देवाः ऋषयश्च प्रमुदिताः सन्तः तं समुपस्थितयौवराज्याभिषेकं सिंहासने भूषयामासुः। तदा च महाराजः पृथुः सिंहासनमलञ्चकार। तदा वेनस्य दुष्कृत्यैः कुपिता जगद्धात्री वसुन्धरा ओषधीः बीजानि च स्वजठरे सङ्गोपयामास। उक्तानि सर्वाण्यपि बीजानि निष्फलानि सञ्जातानि। प्रजाश्च क्षुत्पीडिताः सत्यः करुणं रुरुदुः। एतद्भीष्मं दृश्यं विलोक्य प्रजावत्सलः पृथुः रुडावृतगात्रः प्रज्वलितः सन् स्वकीयं दिव्यं धनुः सज्जं कृत्वा तीक्ष्णशरान् सन्धाय आततायी सन् धरित्रीं हन्तुं प्रवृत्तः। पृथुं यमान्तकशमं वीक्ष्य भयाकुला धरित्री धेनुरूपं प्राप्य पलायितुं प्रारभत। तथा च रक्षकमलभमाना सा धरिणी पृथोः पादमूले निपत्य हे राजन् मां माजहि अहमेव जगताम् आधारभूता अस्मि इति। एवं शरणागतरक्षणं कृत्वा लोकरक्षणं चकार। अग्रिमां कथाम् अग्रिमायां शरण्यां पश्यामः इति वदन् अत्रैव विरंसामि। श्रीकृष्णार्पणमस्तु। इति कथासरणिः। अथ कोशसरणिः। तत्र मधुकृष्णः कोशपाठं करोति। श्रीगुरुभ्यो नमः। हरिः ओम्। उपविष्टेभ्यः आचार्यवर्येभ्यः सादरं प्रणमन् अद्य असुरादैत्यदैतेयधनुजेन्द्रारिदानवाः शुक्रशिष्यादितिसुताः पूर्वदेवाः सुरद्विषः। इदानीम् असुरप्रकरणम्। असुराः अस्यन्ति क्षिपन्ति देवानिति असुराः। दैत्याः दितेः अपत्यानि इति दैत्याः। दैतेयाः इत्यस्यापि स एव अर्थः। धनुजाः धनौ जाताः इति वा अथवा धनोः जाताः इति वा धनुजाः। इन्द्रारयः नाम इन्द्रस्य अरयः इन्द्रारयः। दानवाः धनोरपत्यानि इति दानवाः। शुक्रशिष्याः शुक्रस्य शिष्याः शुक्रशिष्याः। दितिसुताः दित्याख्या कश्यपस्य पत्नी तस्याः सुता। पूर्वदेवाः पूर्वे च ते देवाश्च पूर्वदेवाः अथवा पूर्वं देवाः अन्यायाद्धि देवत्वात् भ्रष्टाः ते पूर्वदेवाः असुराः इत्यर्थः। सुरद्विषः सुरान् द्विषन्ति इति सुरद्विषः इति 10 असुरपर्यायवाचकाः शब्दाः। श्रीकृष्णार्पणमस्तु। धन्यवादः। अधुना अन्तरात्मा पद्यमेकं व्याख्याति। श्रीगुरुभ्यो नमः। हरिः ओम्। मञ्चमधि काशमानान् आचार्यवर्यान् प्रणम्य किञ्चिद्विवक्ष्यामि। न खलु प्रत्येकबोधनीया भवन्तः संस्कृतकवयः कर्णान्तमात्र अविश्रान्तगुणाः स्वशब्द अङ्गहारैः रसिकमनोहराः भवन्ति इति। नैकोऽपि प्रसङ्गः भूतपूर्वो जगति विद्यते यः कविकल्पनातल्पमनारुह्यैव अवसानसारम् आरुरोह इति। तादृशाः कवयः रससिद्धाः अस्मद्देशे विराजन्ते अद्यापि। तदद्य कञ्चन रमणीयं प्रसङ्गं पश्यामः। सीतायाः स्वगृहानीतायाः
रावणः रामकुत्सावचनानि कर्णे जपति स्म। सीता अत्यन्तं श्रमं न जगृहे, किन्तु एकमात्रोत्तरदानेनैव पदमात्रोत्तरदानेनैव गर्हणवाक्यानि अर्हणवाक्यानि चकार। तत् कथमिति सीतारावणसंवादझरी नामके ग्रन्थे कविः कथयति। प्रायः समग्रमपि इदं काव्यम् एतत् संवादरूपमेव वर्तते। अतल्पं निद्रालूरजनिषु कुवाग्दुर्गततमो महाकातर्याढ्यो मनसि विधुतप्रोज्ज्वलयशाः वधान् मांसादानां बहुविमतलाभो जनकजे कथं श्लाघ्यो रामः खल तमसकृन्मास्पृशगिरा इति। चतुर्थपादपर्यन्तं रावणस्य निन्दावचनमिदम्। अतल्पं निद्रालुः, अतल्पं निद्रालुः इति गर्हयति रावणः। सः यद्यपि राजसिंहासनारूढः, किन्तु योग्यः, राजसिंहासनारोहणयोग्यः, किन्तु सः इदानीम् अतल्पं निद्रालुः, तल्पस्य उपरि न स्वपिति। रजनिषु कुवाक् दुर्गततमः, रजनिषु रात्रिकाले अतल्पं निद्रालुः, कुवाक् दुष्टवचाः, दुर्गततमः दुष्टं सम्भाषते एवं दरिद्रः इत्यर्थः, दुर्गतं तमः यस्य इति। महाकातर्याढ्यः मनसि विधुतप्रोज्ज्वलयशाः इति अपरा निन्दा। तन्नाम मनसि महाकातर्याढ्यः, मनसा अधैर्यः इत्यभिप्रायः। विधुतप्रोज्ज्वलयशाः, विधुतम् इत्यस्य त्यक्तम् इत्यर्थः। विधुतं प्रोज्ज्वलयशः, येन सह विधुतप्रोज्ज्वलयशाः, उज्ज्वलयशसा विहीनः इत्यभिप्रायः। मांसादानां वधात् बहुविमतलाभः इति। मांसादानां नाम राक्षसानां वधात् बहुविमतलाभः, विमतः इत्यस्य शत्रुः इत्यर्थः। बहुविमतलाभः इत्यस्य यद्यपि अजातशत्रुत्वं सर्वे वाञ्छन्ते, किन्तु रामः बहुविमतलाभः अस्ति, सर्वे तस्य शत्रवः एव सन्ति इति निन्दा। किन्तु सीता किमुत्तरम् उत्तरते इत्युक्ते, कथं श्लाघ्यो रामः इत्यस्य खल, हे रावण दुष्ट, तम् असकृन् मा स्पृश गिरा, त्वं कदापि तं स्ववचनैः मा स्पृश, गर्हणं तु दूरतोपास्तम् इति। किमेतत्? एतदुत्तरं निरर्थकं, प्रश्नस्य समाधानं न करोति, प्रश्नं न समादधति इति भाति खलु इत्युक्ते, पश्यामः। तमसकृन् मा स्पृश गिरा इत्यत्र तम् इत्यस्य तकारम् इत्यभिप्रायः। तम् इति तत्शब्दस्य द्वितीया विभक्तिरिव तम् इत्यस्य तकारशब्दस्यापि तशब्दस्यापि द्वितीया विभक्तिः तम् इत्येव भवति। एतेषु गर्हवचस्सु तं मा स्पृश, तं नाम रामम् इत्येकः अर्थः, अपरः तम् इत्यस्य अर्थस्तु तकारं मा स्पृश गर्हावचनेषु इति। तेन किं भवति इत्युक्ते, अतल्पं निद्रालुः इत्यत्र तकारनिष्कासने अल्पं निद्रालुः इति भवति। रामः अल्पं निद्रालुः इति। अल्पनिद्रालुत्वं साधकस्य लक्षणं मन्यन्ते साधवः। रजनिषु कुवाक्, रजनिषु इत्यत्र पूर्वमन्वयति। कुवाक् दुर्गततमः इत्यत्र दुर्गतमः, कुवाक् दुर्गततमः इत्यत्र तकारं निष्कासयामश्चेत् कुवाक् दुर्गमः इति भवति। तकारद्वयमपि निष्कासनीयम्, अतः कुवाक् दुर्गमः इत्यस्य भवादृशानां कुवचसां दुर्गमः इति मुमुक्ष्वेकलभ्यः इत्यर्थः पर्यवस्यति। महाकार्याढ्यः, महाकातर्याढ्यः इत्यत्र तकारनिष्कासने महाकार्याढ्यः तन्नाम आरब्धान्तगामी इति भवति। मनसि विधुप्रोज्ज्वलयशाः, विधुतप्रोज्ज्वलयशाः इत्यत्र विधुप्रोज्ज्वलयशाः इति भवति। विधुर्नाम चन्द्रः, विधुवत् प्रोज्ज्वलकीर्तिमान्। वधान् मांसादानां बहुविमतलाभो जनकचे इत्यत्र मांसादानां वधात्, राक्षससंहारात्, बहुविमलाभः इति। विमलाभः इत्यस्य विमलम् आभः कान्तिः यस्य, तादृशः बहुविमलाभः, विमतलाभः इति परित्यज्य बहुविमलाभः हे जनकचे इति रावणः रामं स्तौतीव पर्यवस्यति। तथा च
हे खल तं तकारं मा स्पृश तदेव रामस्य वास्तवद्योतकं भवति इति निन्दन्ती इव सीता चकाशे इति कविः तत्र पूर्वमेव किं जानन्ति भवन्तः इत्यत्र प्रश्नः कृतः आसीत्। मैसूरुनगरवास्तव्ययोः रामशास्त्री श्रीरामशास्त्रिद्वयोः कृतिरियम् इति वदन् अत्रैव अद्यतनव्यापारात् विरमामि। श्रीकृष्णार्पणमस्तु। धन्यवादः। अधुना अग्रिमा सरणिः किं जानन्ति भवन्तः? अद्यतनः प्रश्नः। अधुनैव सुभाषितं श्रुतं भर्तृहरिशतकत्रयात्। तत्र शतकत्रयमस्ति इति ज्ञातं। तत्र किं किं तत् शतकम् इति नाम वक्तव्यम्। एकैकशतकस्यापि प्रत्येकं नाम विद्यते। तादृशशतकत्रयस्य नाम वक्तव्यम्। भर्तृहरिणा तत्र शतकत्रयं रचितं विद्यते। श्रूयते वा? अधुना श्रूयते, उच्यताम्। नीतिशतकं, शृङ्गारशतकं, वैराग्यशतकं। समीचीनमुत्तरम्। समीचीनमुत्तरम्। अधुना ह्यस्तनस्य प्रश्नस्य उत्तरं। तत्र संस्कृतबालादर्शः इत्ययं ग्रन्थः तत्र सर्वैरपि वाचिशिक्षमाणैः प्रथमसांस्कृतैः अध्येतव्यः ग्रन्थः। अस्य ग्रन्थस्य कर्ता कः इति तत्र प्रश्नः ह्यः पृष्टः आसीत्। अस्य ग्रन्थस्य कर्ता भवति KLV शास्त्री महोदयः इत्युक्त्वा अद्यतनीं प्रस्तुतिम् अत्रैव उपसंजिहीर्ष्यामि। नमः सर्वेभ्यः। स्वस्त्यस्तु। श्रीकृष्णार्पणमस्तु।